సమర్పయామి ఆవాహయామి ఆసనం సమర్పయామి నవరత్నఖచితసింహాసనం సమర్పయామి పాదయోః పాద్యం సమర్పయామి హస్తయోః అర్ఘ్యం సమర్పయామి ముఖే అక్కడ సహస్రనామాలని తీసుకోండి కనుక ముఖే ఆచమనీయం సమర్పయామి శుద్ధోదక స్నానం సమర్పయామి వస్త్రార్థం అక్షతాన్ సమర్పయామి యజ్ఞోపవీతార్థం అక్షతాన్ సమర్పయామి దివ్యశ్రీ చందనం సమర్పయామి అలంకరణార్థం అక్షతాన్ సమర్పయామి పుష్పై పూజయామి. అందరూ కూడా స్వామివారి నామస్మరణ చేస్తూ ఉండండి. ఓం కేశవాయ నమః, నారాయణాయ నమః, మాధవాయ నమః, గోవిందాయ నమః, విష్ణవే నమః, మధుసూదనాయ నమః, త్రివిక్రమాయ నమః, వామనాయ నమః, శ్రీధరాయ నమః, ఋషికేశాయ నమః, పద్మనాభాయ నమః, దామోదరాయ నమః, శంకరశనాయ నమః, వాసుదేవాయ నమః, ప్రద్యుమ్నాయ నమః, అనిరుద్ధాయ నమః, పురుషోత్తమాయ నమః, అధోక్షరాయ నమః, అచ్యుతాయ నమః, జనార్దనాయ నమః, వివేంద్రాయ నమః, హరవే నమః, శ్రీకృష్ణాయ నమః, శ్రీకృష్ణపరబ్రహ్మణే నమో నమః. ఓం దత్తాత్రేయాయ నమః, మహాయోగినే నమః, యోగీశాయ నమః, అమరబ్రహ్మే నమః, మనవే నమః, నిగుంబరాయ నమః, బాలాయ నమః, మాయాముగ్ధాయ నమః, మదాపహాయ నమః, మధుతాయ నమః, మహానాథాయ నమః, శంకరాయ నమః, అమరవల్లభాయ నమః, ఆదిదేవాయ నమః, పురాణ ప్రభవే నమః, ఈశ్వరాయ నమః, సర్వే నమః, సత్యమృతే నమః, భవాయ నమః, సర్వాత్మనే నమః, సత్యసాగరాయ నమః, సత్యనభే నమః, ఆత్మసాక్షిణే నమః, అమరాధిపాయ నమః, భూకృతే నమః, భూతాత్మనే నమః, భూతసమృతాయ నమః, భూతసంభవాయ నమః, భూతభావాయ నమః, భూతాయ నమః, మహానాథాయ నమః, శంకరాయ నమః, అమరవల్లభాయ నమః, భావాయ నమః, భూతవీరాయ నమః, భూతధారణాయ నమః, భూతసాక్షిణే నమః, భూతాయ నమః, భూతానాం పరమాంగతయే నమః, భూతసంగవినహార్వే నమః, భూతాత్మనే నమః, భూతశంకరాయ నమః, భూతనాథాయ నమః, మహానాథాయ నమః, ఆదినాథాయ నమః. అందరూ కూడా స్వామివారి నామస్మరణ చేస్తూ స్వామివారికి సహస్ర మల్లెపూల పూజా కార్యక్రమం జరుగుతుంది. అందరూ కూడా నమస్కారం చేసుకోండి. మహేశ్వరాయ నమః, సర్వభద్రవాసాత్మనే నమః, భూత సంభావనాశనాయ నమః, సర్వాత్మనే నమః, సర్వకృతే నమః, సర్వాయ నమః, సర్వస్య నమః, సర్వజ్ఞాయ నమః, సర్వమయాయ నమః, సర్వసాక్షిణే నమః, బృహద్దానవే నమః, సర్వవీరే నమః, సర్వమంగళాయ నమః, శాంతాయ నమః, సత్యాయ నమః, శివాయ నమః, పూర్ణాయ నమః, ఏకాగ్నే నమః, కమలాపరియ నమః, రామాయ నమః, రామప్రియాయ నమః, రామజ నమః, రామకారుణాయ నమః, శుద్ధాత్మనే నమః, భావనాయ నమః, ఆనందాయ నమః, ప్రతీకాయ నమః, పరమాత్మనే నమః, శిరాశయ నమః, హే నమః, భువాయ నమః, వలయాయ నమః, సిద్ధార్థాయ నమః, పరమాత్మనే నమః, సిద్ధానాం పరమాత్మనే నమః, సిద్ధసిద్ధాయ నమః, సాక్షాయ నమః, సాధనాయ నమః, ఉత్తమాయ నమః, శోషణాయ నమః, సుమేధనాయ నమః, సిద్ధపురే నమః, భుజంద్రాయ నమః, నమః, బాహవే నమః, వ్యక్తపురుషాయ నమః, ఓం భగవానందవర్ధనాయ నమః, ప్రాజ్ఞాయ నమః, ప్రజ్ఞాయ నమః, పరమాత్మనే నమః, పరాపరజ్ఞాయ నమః, యుక్తాయ నమః, సత్యప్రకాశాయ నమః, దయావతే నమః, దయావతే నమః, భగవతే నమః, భావనే నమః, భావాగ్నే నమః, భావధారణాయ నమః, భూతాభువానాశనాయ నమః, పుష్పవరే నమః, పండితాయ నమః, బుధాయ నమః, ప్రత్యక్షవస్తురూపాయ నమః, విశ్వాత్మనే నమః, ప్రత్యేకర్మ సనాతనాయ నమః, ప్రమాణవదాయ నమః, ప్రత్యాహారయోగికాయ నమః, ప్రణవాయ నమః, ప్రణవాతీతాయ నమః, ప్రణవాయ నమః, ప్రణవాత్మాయ నమః, మృత్యుంజయాయ నమః, విశ్వాత్మనే నమః, శంకరాత్మనే నమః, పరస్మభ్యాయ నమః, పరమాయ నమః, తురుజ్ఞేయాయ నమః, పరమాత్మనే నమః, సంస్కృతాయ నమః, బ్రహ్మేకారాయ నమః, భువాయ నమః, భగవతాయ నమః, చిదంబరాయ నమః, సిద్ధివాసాయ నమః, చిరాకాశాయ నమః, చిరుత్తమాయ నమః, సిద్ధసిద్ధిని సిద్ధాత్మనే నమః, దేవానాం పరమాగరయ నమః, చేత్యాయ నమః, భూతనాథాయ నమః, చేతానాం సిద్ధవిగ్రహాయ నమః, చిత్తాత్మనే నమః, చేతనారూపాయ నమః, లసత్తంగవలోచనాయ నమః, పరబ్రహ్మణే నమః, పరంజ్యోతిషే నమః, పరంధామనే నమః, వ్రతరుషే నమః, పరంశూరాయ నమః, పరమేంద్రాయ నమః, పరద్రాయ నమః, పరమోహదాయ నమః, క్షేత్రజ్ఞాయ నమః, క్షేత్రగాయ నమః, క్షేత్రాయ నమః, క్షేత్రాధారాయ నమః, పరమయాయ నమః, క్షేత్రశూన్యాయ నమః, శాస్త్రాయ నమః, క్షేత్రవతాయ నమః, భువనాయ నమః, యోగేంద్రాయ నమః, యోగవిద్యాయ నమః, యోగాయ నమః, విద్యాత్మయ విద్యాసురాయ నమః, యోగమాయాధరాయ నమః, స్థానవాయ నమః, అధరాయ నమః, కమలాప్రియాయ నమః, యోగేశాయ నమః, యోగాయ నమః, జ్ఞాన నమః, యోగజ్ఞాన నమః, శాయ నమః, యోగబాలాయ నమః, యోగబాలాయ నమః, సంసారాయ నమః, జ్ఞాన నమః, విద్యాయ నమః, విద్యాయ నమః, విద్యాయ నమః, విద్యాయ నమః, యుక్తాయ నమః, శ్రాయ నమః, గణాయ నమః, గణాకారాయ నమః, గంభీరాయ నమః, గణాయ నమః, గోవిందాయ నమః, గోవిందాయ నమః, గోత్రాయ నమః, గోవయాయ నమః, భావ సంవత్సరాయ నమః, గోశాస్త్రాయ నమః, గోత్రాయ నమః, గాంధరాయ నమః, శంకరాయ నమః, యోగయుక్తాయ నమః, భవయుక్తాయ నమః, శంకరముక్త సమార్మణీయ నమః, సజా సహజాయ నమః, సకలేశాయ నమః, కార్తవీర్య పరప్రదాయ నమః, సర్వశ నమః, ప్రజాయ నమః, పుంస నమః, పావనాయ నమః, పావనాశ నమః, పరాపరం నమః, వరం జ్యోతిష నమః, పురాతన నమః, నానా జ్యోతిష నమః, అనేకాత్మ నమః, స్వయం జ్యోతిష నమః, సదాశివాయ నమః, దివ్య జ్యోతిరాయ నమః, సత్వవిజ్ఞాన భాస్కరాయ నమః, నిత్యశుద్ధాయ నమః, పురాయ నమః, భువనాయ నమః, ప్రకాశాయ నమః, ప్రకటాద్భవాయ నమః, ప్రభావాయ నమః, ప్రేషాయ నమః, ప్రవిక్రమాయ నమః, యోగినే నమః, యోగాయ నమః, యోగవాయ నమః, యోగభ్యాస ప్రకాశాయ నమః, యోక్త్రే నమః, మోక్త్రే నమః, విధాత్రే నమః, ధాత్రే నమః, రాత్రే నమః, రాజాయ నమః, సిద్ధిబుద్ధాయ నమః, నిత్యబుద్ధాయ నమః, సత్యాయ నమః, సత్యవరాక్రమాయ నమః, సత్యశుద్ధవరాయ నమః, సత్వాయ నమః, సత్వరాంగడే నమః, శ్రీరాయ నమః, విజయ నమః, ఉజ్జయవతే నమః, శ్రీనివాసాయ నమః, అమరార్చనాయ నమః, శ్రీవే నమః, శ్రీవే నమః, శ్రేష్ఠాయ నమః, శ్రేయస్కరాయ నమః, ప్రాజ్ఞాయ నమః, త్యాగ్నే నమః, త్యాగాత్మ సంపన్నాయ నమః, త్యాగాత్మ నమః, త్యాగవిగ్రహ నమః, త్యాగలక్ష్మీయాగ్నే నమః, త్యాగాయ నమః, త్యాగార్ణాయ నమః, భోగాయ నమః, భోక్తృకమలాసనాయ నమః, భోగ్యాయ నమః, భోగసాధనకారణాయ నమః, భోగినాయ నమః, భోగార్థ సంపన్నాయ నమః, భోగినాయ ప్రకాశాయ నమః, యోగాయ నమః, కేశవాయ నమః, కృష్ణాయ నమః, కంగాసరే నమః, కమలాలయాయ నమః, భూర్యాయ నమః, హే నమః, జ్ఞానఖండనాయ నమః, మహాదాయ నమః, మదాపయ నమః, మహేశ संसार ओम विश्वरूपाय नमः सनातनाय नमः नैकरूपाय नमः विरूपात्मने नमः नैकबोधमयाय नमः नैकनाममयाय नमः नैकविद्याविवर्धनाय नमः एकाय नमः एकान्तिकाय नमः नानाभावविवर्जिताय नमः एकाक्षराय नमः बीजाय नमः पूर्णबिम्बाय नमः सनातनाय नमः मन्त्रवीर्याय नमः मन्त्रबीजाय नमः शास्त्रवीर्याय नमः जगत्पतये नमः नानावीर्यधराय नमः चक्रेशाय नमः पृथिवीपतये नमः प्राणेशाय नमः प्राणदाय नमः प्राणाय नमः प्राणायामपरायणाय नमः प्राणपञ्चकनिर्मुक्ताय नमः कोशपञ्चकवर्जिताय नमः निश्चलाय नमः निष्कलाय नमः असङ्गाय नमः निष्प्रपञ्चाय नमः निरामयाय नमः निराधाराय नमः निराकाराय नमः निर्विकाराय नमः निरञ्जनाय नमः निष्प्रतीताय नमः निराभासाय नमः निरासक्ताय नमः निराकुलाय नमः ओं निष्ठा सर्वगताय नमः निरारम्भाय नमः ओं निराश्रयाय नमः निरन्तराय नमः सत्त्वगोप्त्रे नमः शान्ताय नमः दान्ताय नमः महामुनये नमः निःशब्दाय नमः सुकृताय नमः स्वस्थाय नमः सत्यवादिने नमः ओं सुरेश्वराय नमः ज्ञानदाय नमः ज्ञानविज्ञानने नमः ज्ञानात्मने नमः आनन्दपूरिताय नमः ज्ञानयज्ञवेदान्तक्षाय नमः ओं ज्ञानाग्नये नमः ज्वलनाय नमः बुद्धाय नमः दयावते नमः भवरोगारये नमः ओं चिकित्साचरमागतये नमः ओं चन्द्रमण्डलमध्यस्थाय नमः चन्द्रकोटिसुशीतलाय नमः ओं यन्त्रकृते नमः परमाय नमः यन्त्रिणे नमः यन्त्रारूढपराजिताय नमः यन्त्रविदे नमः यन्त्रवासाय नमः यन्त्राधाराय नमः ओं धराधराय नमः तत्त्वज्ञाय नमः ओं तत्त्वभूतात्मने नमः महतत्त्वप्रकाशकाय नमः तत्त्वसङ्ख्यानयोगज्ञाय नमः साङ्ख्यशास्त्रप्रवर्तकाय नमः अनन्त विक्रमाय नमः देवाय नमः माधवाय नमः धनेश्वराय नमः साधवे नमः साधुपरिष्ठात्मने नमः सावधानाय नमः ओं अमरोत्तमाय नमः निस्सङ्कल्पाय नमः निराधाराय नमः दुर्दर्धाय नमः आत्मविदे नमः पतये नमः ओं आरोग्यसुखदाय नमः प्रवराय नमः वासवाय नमः परेशाय नमः परमोदराय नमः ओं प्रत्यक्चैतन्यदुर्गमाय नमः ओं दुर्धर्षाय नमः दुरावासाय नमः दूरत्वपरीनाशनाय नमः वेदविदे नमः वेदकृते नमः वेदाय नमः वेदात्मने नमः विमालाशयाय नमः विविक्तसेविने नमः ओं संसारश्रमनाशनाय नमः ब्रह्मयोनये नमः ब्रह्मद्योनये नमः विश्वयोनये नमः विदेहवते नमः ओं विशालाक्षाय नमः विश्वनाथाय नमः ओं हाटकाङ्गादभूषणाय नमः ओं अबाध्याय नमः जगदाराध्याय नमः जगद्दार्जवपालनाय नमः जनपते नमः धनवते नमः धर्मिणे नमः धर्मगाय नमः ओं धर्मवर्धनाय नमः अमृताय नमः शाश्वताय नमः साध्याय नमः सिद्धिदाय नमः सुमनोहराय नमः ओं खलु ब्रह्म खलुस्थानाय नमः मुनीनां परमागतये नमः ओं उपद्रष्टे नमः श्रेष्ठाय नमः शुचिर्भूताय नमः अनामयाय नमः वेदसिद्धान्तवेद्याय नमः मानसाह्लादवर्धनाय नमः देहधन्याय नमः गुणाधन्याय नमः लोकाधन्याय नमः विवेकविदे नमः दुष्टस्वप्नहाराय नमः गुरवे नमः ओं गुरुवरोत्तमाय नमः कर्मिणे नमः गर्वविनिर्मुक्ताय नमः सन्यासिने नमः साधकेश्वराय नमः सर्वभावविहीनाय नमः ओं तृष्णासङ्गविवारकाय नमः त्यागिने नमः त्यागवपुषे नमः त्यागाय नमः त्यागदासविवर्जिताय नमः त्यागकारणत्यागात्मने नमः ओं सद्गुरवे नमः सुखदायकाय नमः दक्षाय नमः दक्षादिव्यवन्द्याय नमः ओं ज्ञानवादप्रवर्तकाय नमः शब्दब्रह्ममयात्मने नमः शब्दब्रह्मप्रकाशवते नमः ग्रसिष्णवे नमः प्रभविष्णवे नमः सहिष्णवे नमः ओं विगतान्तराय नमः विद्वत्तमाय नमः महावन्द्याय नमः ओं विशालोत्तम वाङ्मनये नमः ओं ब्रह्मविदे ब्रह्मभावाय नमः ब्रह्मभावाय नमः ब्रह्मर्षये नमः ब्रह्मणप्रियाय नमः ब्रह्मणे नमः ब्रह्मप्रकाशात्मने नमः ओं ब्रह्मविद्याप्रकाशकाय नमः अत्रिवंशप्रभूतात्मने नमः ओं तापसोत्तमवन्दिताय नमः आत्मवासिने नमः विधेयात्मने नमः अत्रिवंशविवर्धनाय नमः प्रवर्तनाय नमः निवृत्तात्मने नमः प्रलयोदकसन्निधये नमः नारायणाय नमः महागर्भाय नमः ओं भार्गवप्रियकृत्तमाय नमः सङ्कल्पदुःखदलयाय नमः संसारतमोनाशनाय नमः त्रिविक्रमाय नमः त्रिधाकाराय नमः त्रिमूर्तये नमः त्रिगुणात्मकाय नमः भेदत्रय हराय नमः तापत्रय निवारकाय नमः दोषत्रय विभेदनाय नमः संसाय च खण्डनाय नमः ओं अशंसाय नमः असम्मूढाय नमः अवादिने नमः राजवन्दिताय नमः राजयोगिने नमः महायोगिने नमः स्वभावगलिताय नमः ओं पुण्यश्लोकाय नमः पवित्राङ्घ्रये नमः ओं ध्यानयोगपरायणाय नमः ध्यानस्थाय नमः ध्यानगम्याय नमः विधेयात्मने नमः पुरातनाय नमः विज्ञेयाय नमः ओं अंतरात्मने नमः मुख्यबिम्बसनातनाय नमः जीवसञ्जीवनाय नमः जीवाय नमः चिद्विलासाय नमः चिदाश्रयाय नमः महेन्द्राय नमः ओं अमरमान्याय नमः योगेन्द्राय नमः योगोत्तमाय नमः योगधर्माय नमः योगाय नमः तत्त्वाय नमः तत्त्वविनिश्चयाय नमः नैकबाहवे नमः अनन्तात्मने नमः नैका नाम पराक्रमाय नमः नैकाक्षिणे नमः नैकपादाय नमः नाथनाथाय नमः उत्तमोत्तमाय नमः सहस्रशीर्षे नमः पुरुषाय नमः सहस्राक्षाय नमः सहस्रपदे नमः ओं सहस्ररूपदृशे नमः ओं सहस्रारमयोद्धवाय नमः त्रिपादपुरुषाय नमः त्रिपादूर्ध्वाय नमः शून्यात्मने नमः शून्यभावनाय नमः अन्तःपूर्णाय नमः बहिर्पूर्णाय नमः ओं पूर्णात्मने नमः पूर्णभावनाय नमः अन्तस्त्याग्ने नमः अन्त्यस्त्यागिने नमः ओं बहिस्त्यागिने नमः त्यागात्मने नमः सर्वयोगवते नमः अन्तर्योगिने नमः बहिर्योगिने नमः सर्वयोगपरायणाय नमः अन्तर्भोगिने नमः बहिर्भोगिने नमः ओं सर्वभोगविदुत्तमाय नमः अन्तर्निष्ठाय नमः बहिर्निष्ठाय नमः सर्वनिष्ठामयाय नमः बाह्यान्तर्विमुक्ताय नमः ओं बाह्यान्तर्विवर्जिताय नमः शान्ताय नमः ओं शुद्धाय नमः ओं विशुद्धाय नमः निर्वाणाय नमः प्रकृतेः पराय नमः कालाय नमः कालनेमने नमः कालकालाय नमः जनेश्वराय नमः कालात्मने नमः ओं कालकर्त्रे नमः कालज्ञाय नमः कालनाशनाय नमः कैवल्यपददात्रे नमः कैवल्यसुखदायिकाय नमः कैवल्यकलनाथाय नमः निर्भराय नमः हर्षवर्धनाय नमः ओं हृदयस्थाय नमः ऋषिकेशाय नमः गोविन्दाय नमः गर्भवर्जिताय नमः सकलागमपूज्याय नमः निगमाय नमः निगमाश्रयाय नमः पराशक्तये नमः पराकीर्तये नमः ओं परावृत्तये नमः निधिस्कृतये नमः परविद्यापराक्षान्तये नमः ओं विभक्तये नमः युक्तसद्गतये नमः स्वप्रकाशाय नमः प्रकाशात्मने नमः ओं परसंवेदनात्मकाय नमः ओं स्वसेव्याय नमः स्वविदां स्वात्मने नमः ओं स्वसंवेद्याय नमः अनघाय नमः क्षमिणे नमः स्वानुसन्धानशीलात्मने नमः ओं स्वानुसन्धानगोचराय नमः स्वानुसन्धानशून्यात्मने नमः स्वानुसन्धानाश्रयाय नमः ओं स्वबोधदर्पणाय नमः ओं अभङ्गाय नमः ओं कन्दर्पकुलनाशनाय नमः ब्रह्मचारिणे नमः ब्रह्मवेत्रे नमः ब्राह्मणाय नमः ब्रह्मवित्तमाय नमः तत्त्वबोधाय नमः ओं सुधावर्षाय नमः पावनाय नमः पापपावकाय नमः ब्रह्मसूत्राधार निर्णयाय नमः ब्रह्मसूत्रविधेयात्मने नमः अत्यन्तिकाय नमः महाकल्पाय नमः सङ्कल्पावर्तनाशनाय नमः आधिव्याधिहराय नमः ओं संशयार्णवशोषकाय नमः तत्त्वात्मज्ञानसन्देशाय नमः महानुभवबोधकाय नमः ओं आत्मानुभवसम्पन्नाय नमः स्वानुभाव सुखाश्रयाय नमः अचिन्त्याय नमः बृहद्भानवे नमः ओं प्रमोदोत्कर्षनाशनाय नमः अनिकेतप्रशान्तात्मने नमः शून्यवासाय नमः जगद्वपुषे नमः चिद्गतये नमः चिन्मयाय नमः चक्रिणे नमः ओं मायाचक्रप्रवर्तकाय नमः सर्ववर्णविदारम्भिणे नमः ओं सर्वारम्भपरायणाय नमः पुरायणाय ओं पुराणाय नमः प्रवराय नमः दात्रे नमः सुन्दराय नमः कनकाङ्गदिने नमः ओं अनसूयात्मजाय नमः दत्ताय नमः सर्वज्ञाय नमः सर्वकामदाय नमः कामजिते नमः कामपालाय नमः कामिने नमः कामप्रदागमाय नमः ओं कामवते नमः कामपोषाय नमः सर्वकामनिवर्तकाय नमः सर्वकर्मफलोत्पत्तये नमः ओं सर्वकामफलप्रदाय नमः सर्वकर्मफलैः पूज्याय नमः सर्वकर्मफलाश्रयाय नमः विश्वकर्मणे नमः कृतात्मने नमः ओं कृतज्ञाय नमः ओं सर्वसाक्षिकाय नमः सर्वारम्भपराय नमः ओं जडोन्मत्तपिशाचवते नमः भिक्षवे नमः भिक्षाकराय नमः भैक्षाहरिणे नमः निराश्रमिणे नमः ओं अकूलाय नमः अनुकूलाय नमः विकलाय नमः अकलाय नमः जटिलाय नमः ओं वनचारिणे नमः दण्डिने नमः मुण्डिने नमः गण्डिने नमः ओं देहधर्मविहीनात्मने नमः एकाकिने नमः सङ्गवर्जिताय नमः आश्रमिणे नमः अनाश्रमारम्भाय नमः ओं अनाचारिणे नमः कर्मवर्जिताय नमः असन्देहिने नमः सन्देहिने नमः ओं न किञ्चिन्न च किञ्चनाय नमः नृदेहिने नमः देहशून्याय नमः नाभाविने नमः ओं भावनिर्गताय नमः नाब्रह्मणे नमः ओं परब्रह्मणे नमः ओं स्वयमेव निराकुलाय नमः अनघाय नमः गुरवे नमः नाथनादोत्तमाय नमः गुरवे नमः द्विभुजाय नमः प्राकृताय नमः जनकाय नमः पितामहाय नमः अनात्मने नमः न च नानात्मने नमः नेतये नमः नीतिमतां वराय नमः सहजाय नमः सदृशाय नमः ओं सिद्धाय नमः एकाय नमः ओं चिन्मात्राय नमः नकर्त्रे नमः कर्त्रे नमः भोक्त्रे नमः भोगविवर्जिताय नमः ओं तुरीयाय नमः ओं तुरीयातीयतीताय नमः स्वच्छाय नमः सर्वमयाय नमः सर्वाधिष्ठानरूपाय नमः ओं सर्वाध्यायवर्जिताय नमः सर्वलोकनिवासितात्मने नमः ओं सकलोत्तमवन्दिताय नमः देहभृते नमः देहकृते नमः देहात्मने नमः ओं देहभावनाय नमः देहिने नमः देह विभक्ताय नमः देहभावप्रकाशनाय नमः लयस्थाय नमः लयविदे नमः लयाभावाय नमः बोधवते नमः लयातीताय नमः लयस्यान्ताय नमः लयाभावनिवारणाय नमः विमुखाय नमः प्रमुखाय नमः प्रत्यङ्मुख। वदाचराय नमः विश्वभुजे नमः ओं विश्वधृषे नमः ओं विश्वाय नमः विश्वक्षेमकराय नमः ओं अविक्षिप्ताय नमः प्रमादने नमः परर्धये नमः परमार्धदृशे नमः स्वानुभावविहीनाय नमः स्वानुभावप्रकाशनाय नमः निरीन्द्रयाय नमः ओं निर्बुद्धये नमः निराभासाय नमः निराकृतये नमः निराहङ्काराय नमः रूपात्मने नमः निर्वपुषे नमः ओं सकलाश्रयाय नमः शोकदुःखहराय नमः ओं भोगमोक्षफलप्रदाय नमः सुप्रसन्नाय नमः सूक्ष्माय नमः शब्दब्रह्मार्थसङ्ग्रहाय नमः ओं आगमापाय शून्याय नमः स्थानदाय नमः सदाङ्गतये नमः कृताय नमः सुकृताय नमः कृतकर्म विनिर्वृताय नमः ओं भेदत्रयहराय नमः ओं देहत्रय विनिर्गताय नमः ओं सर्वकाममयाय नमः सर्वकामनिवर्तकाय नमः सिद्धेश्वराय नमः जनाय नमः पञ्चबाणदर्पहुतासनाय नमः ओं चतुरक्षरबीजात्मने नमः स्वभुवे नमः ओं चित्तीर्की भूषणाय नमः अगाधबुद्धये नमः अक्षब्धाय नमः ओं चन्द्रसूर्याग्निलोचनाय नमः ओं यमदंष्ट्राय नमः अधिसंहत्रे नमः ओं परमानन्दसागराय नमः ओं लीलाविश्वम्भराय नमः भानवे नमः भैरवाय नमः भीमलोचनाय नमः ब्रह्मचर्माम्बराय नमः कालाय नमः अचलाय नमः ओं चलनान्तकाय नमः आदिदेवाय नमः जगद्योनये नमः ओं वासवारिविमर्दनाय नमः ओं विकर्माकर्मज्ञाय नमः अनन्यगमकाय नमः आगमाय नमः अबद्धकर्मशून्याय नमः कामरागकुलक्षयाय नमः योगान्धकाराय नमः योगान्धकारमधनाय नमः पद्मजन्मादिवन्दिताय नमः भक्तकामाय नमः अग्रजाय नमः चक्रिणे नमः ओं भावकाय नमः भेदान्तकाय नमः महते नमः अग्र्याय नमः निगूढाय नमः ओं गोचरान्तकाय नमः कालाग्निशमनाय नमः ओं शङ्खचक्रपद्मगदाधराय नमः दीप्ताय नमः दीनपतये नमः शास्त्रे नमः स्वच्छन्दाय नमः मुक्तिदायकाय नमः व्योमधर्माम्बरधाराय नमः ओं भेत्रे नमः भस्मधारिणे नमः धराधराय नमः धर्मगुप्ताय नमः अन्वयात्मने नमः ओं व्यतिरेकार्धनिर्णयाय नमः ओं एकानेकगुणाभासभासाय नमः ओं निर्भासवर्जिताय नमः भावाभावस्वभावात्मने नमः भावाभावविभावविदे नमः ओं योगिहृदयविश्रामाय नमः आनन्दविद्याविवर्धनाय नमः विघ्नान्तकाय नमः ओं त्रिकालज्ञाय नमः ओं द्रां तत्त्वात्मज्ञानसागराय नमः ओं श्रीदत्तात्रेय सहस्रनाम सम्पूर्णः। ततः दत्तात्रेय अष्टोत्तरशतनाम ओं अनसूयासुताय नमः दत्ताय नमः अत्रिपुत्राय नमः महामुनये नमः योगीन्द्राय नमः पुण्यपुरुषाय नमः देवेशाय नमः जगदीश्वराय नमः परमात्मने नमः परस्मै ब्रह्मणे नमः सदानन्दाय नमः जगद्गुरवे नमः नित्यतृप्ताय नमः निर्विकाराय नमः निर्विकल्पाय नमः निरञ्जनाय नमः गुणात्मकाय नमः गुणातीताय नमः ओं ब्रह्म विष्णुशिवात्मकाय नमः नानारूपधराय नमः नित्याय नमः शान्ताय नमः ओं दान्ताय नमः कृपानिधये नमः भक्तिप्रियाय नमः भवहराय नमः भगवते नमः भवनाशनाय नमः आदिदेवाय नमः महादेवाय नमः ओं भुवनेश्वराय नमः वेदाय नमः वरदाय नमः विश्वरूपाय नमः अव्ययाय नमः हरये नमः सच्चिदानन्दाय नमः सर्वेशाय नमः योगीशाय नमः ओं भक्तवत्सलाय नमः दिगम्बराय नमः दिव्यमूर्तये नमः दिव्यभूतिविभूषणाय नमः अनादिसिद्धाय नमः सुलभाय नमः ओं पुरुषोत्तमाय नमः ओं लोकनाथाय नमः पुराणपुरुषाय नमः अनघाय नमः अपारमहिम्ने नमः अनन्ताय नमः ओं आद्यन्तरहिताकृतये नमः ओं संसारवनदावाग्नये नमः ओं भवसागरतारकाय नमः श्रीनिवासाय नमः विशालाक्षाय नमः क्षीराब्धिसेनाय नमः अच्युताय नमः ओं सर्वपापक्षयकराय नमः ओं तापत्रयनिवारणाय नमः ओं लोकेशाय नमः सर्वभूतेशाय नमः व्यापकाय नमः करुणामयाय नमः ब्रह्मादिवन्दितपदाय नमः मुनिवन्द्याय नमः स्तुतिप्रियाय नमः ओं नामरूपक्रियातीताय नमः निस्पृहाय नमः निर्मलात्मकाय नमः मायाधीशाय नमः महात्मने नमः महादेवाय नमः देव्ये नमः पद्मन्ये नमः पद्मगन्धिन्ये नमः पुण्यगन्धाय नमः विप्रन्नाय नमः प्रसादाय मुखे नमः मृदाय नमः चन्द्राधराय नमः चन्द्राय नमः चन्द्रसहोदर्ये नमः चतुर्भुजाय नमः चतुर्रूपाय नमः इन्द्राय नमः इन्द्रशीताय नमः आह्लादजनन्ये नमः पुष्ट्ये नमः शिवाय नमः शिवकर्ये नमः सत्ये नमः कमलाय नमः सुब्रह्मण्ये नमः तुष्टे नमः दारिद्र्ये नमः धन्ये नमः कृष्णन्ये नमः शान्ताय नमः शुक्लमाल्याम्बराय नमः श्रिये नमः भास्कर्ये नमः बिलोनिकाय नमः परारोहाय नमः शशिने नमः चन्द्राय नमः गुणाङ्गाय नमः हरिये नमः हेममालिन्ये नमः भगवान्यगर्ये नमः विद्याय नमः श्रेणस्वाम्ये नमः गोपप्रदाय नमः गोपालकृष्णगणानन्दाय नमः वरलक्ष्मी नमः वसुप्रदाय नमः विभाय नमः हिरण्यप्रादाय नमः समुद्रतनयाय नमः धियाय नमः मङ्गलादेव्यै नमः विष्णुवक्षस्थलस्थिताय नमः विष्णुपत्ये नमः वसुनाथाय नमः नारायणसमाश्रिताय नमः दारिद्र्यध्वंसिन्ये नमः देव्यै नमः सर्वपर्वमालिन्ये नमः नवदुर्गाय नमः गये नमः परमविष्णुवात्मनाय नमः त्रिकालगुणसम्पन्नाय नमः भुवनेश्वर्ये नमः नानाविध परिमलपत्रपुष्पपूजां समर्पयामि यज्ञदत्तात्रेयस्वामिने नमः नानाविध परिमलपत्रपुष्पपूजां समर्पयामि धूपमाघ्रापयामि। वनस्पत्यर्भगवद्देव्यो नानागन्धैः सुसुरदाघयसर्वदेवानां भुवो प्रकृत्यताम् यज्ञदत्तात्रेयस्वामिने नमः धूपमाघ्रापयामि। संयुक्तं मणिना योजितं प्रियं गृहाणमङ्गलं दैवं त्रिलोकनिवरापः भक्त्या देवं प्रेच्छामि देवाय परमात्मने त्राहि मां नरकात् घोरात् दिव्यज्योतिर्नमोऽस्तु ते। यज्ञदत्तात्रेयस्वामिने नमः। మంత్రపుష్పానికి కావాలి. ఎందుకు ఇంకేందా? ఏకాంతం.